नमस्काराः सुहृदः सिद्धान्तकौमुद्याः भ्वादिप्रकरणपाठे समेषां श्रोतॄणां स्वागतम् अस्ति। अद्य 19-अधिक-100तमः पाठः प्रारभ्यते। विगते पाठे उदयति विततोर्ध्वरश्मिरज्जौ इति माघीय श्लोकस्य प्रथमचरणे उदयति इत्यत्र परस्मैपदविषयिणीं शङ्काम् उत्थाप्य समाधानं विहितं। यदिदम् आत्मनेपदिनः अयधातोः रूपं नास्ति, किन्तु किट किट कटी गतौ इत्यत्र कटी इत्यत्र प्रश्लिष्टः यः ई धातुः तस्य रूपम् अस्ति। अप्रथमासामानाधिकरण्ये लटः स्थाने शत्रादेशे उदयत् इत्यस्य सप्तम्यकवचने उदयति इति रूपम्। अतः शङ्कायाः अवसरो नास्ति। समाधानम् अन्यदपि कृतं यत् अनुदात्तत्वलक्षणम् आत्मनेपदम् अनित्यं भवति। अनित्यत्वात् क्वचित् न प्रवर्तते। तस्य अनित्यत्वज्ञापनस्य ज्ञापकम् अस्ति चक्षिङ् इति धातोः अनुदात्तेतः ङित्करणम्। अन्यथा अनुदात्तेत्वात् एव आत्मनेपद लाभे जाते तत्र ङित्करणं किमर्थम्? तद् व्यर्थं प्रतिभाति, व्यर्थं सद् ङित्करणं ज्ञापयति यत् अनुदात्तत्वलक्षणम् आत्मनेपदम् अनित्यं भवति। अतः नित्यात्मनेपद विधानाय तत्र ङित्करणं सार्थकम्। अग्रे ग्रन्थः अस्ति। कः ग्रन्थः अस्ति? वादित्वात् ववये वय धातुः अस्ति, एवं वकारादिः अस्ति। अतः लिटि लकारे वकारादित्वात् अस्य एत्वाभ्यास लोपौ न भवतः, तस्मात् ववये इति रूपं भवति। अग्रे मय धातुः लिटि मेये एत्वाभ्यास लोपेन, चय धातुः चेये, तय धातुः तेये इत्यादीनि रूपाणि भवन्ति। एषु धातुषु एत्वाभ्यास लोपौ भवतः। अग्रे णोपदेशः णय धातुः अस्ति। णोनः इति सूत्रेण णकारस्य नकारादेशे लटि नयते इति रूपं भवति। तत्र णोपदेश फलं दर्शयति। प्रणयते, प्र इति उपसर्गयोगे प्रनयते। अत्र प्र इति उपसर्गे णत्वनिमित्तं यो रेफः, तस्मात् परस्य धातोः नकारस्य णकारादेशो भवति, णत्वं भवति। उपसर्गाद समासेपि णोपदेशस्य इति सूत्रेण। तदर्थम् एव धातोः णोपदेशत्वम् अस्ति। यदि धातुः णोपदेशः न पठ्येत तर्हि तस्य नकारस्य प्रादिभ्यः उपसर्गेभ्यः परत्वे सति णत्वं न स्यात्। णत्व विधानार्थं णोपदेशकरणम्। अस्य नय धातोः लिटि एत्वाभ्यास लोपेन नेये इत्यादीनि रूपाणि भवन्ति। एवं प्रकारेण अय धातुम् आरभ्य णय धातु पर्यन्तं ये धातवः उक्ताः तेषां सर्वेषां रूपाणि उक्तानि। अग्रे धातुपाठः अस्ति दय दान गति रक्षण हिंसा दानेषु। दय धातुः दाने अर्थे, गतौ अर्थे, रक्षणे अर्थे, हिंसायाम् अर्थे, आदाने अर्थे च विद्यते। आदानं किम् उच्यते? आदानं ग्रहणं, स्वीकरणम्।
अस्य धातोः रूपाणि लटि दयते दयेते दयन्ते इत्यादीनि। लिटि लकारे लिटि परे दय धातोः आम प्रत्ययो भवति। आम प्रत्यय विधायकं सूत्रं पूर्वम् उक्तं दयायासश्च। दय धातोः अय धातोः आस धातोश्च लिटि लकारे आम प्रत्ययो भवति। यथा अस धातु अय धातोः भवति अयाञ्चक्रे इति रूपम् उक्तं तथैव दय धातोरपि भवति। अतः आम प्रत्यये आमः इति लिटो लुकि क्रिलिट भूलिट अस्लिट इत्येतेषाम् अनुप्रयोगे जाते क्रिलिट इत्यनुप्रयोगे रूपं भवति दयाञ्चक्रे। दय धातोः आत्मनेपदित्वात् तत्र अनुप्रयोज्यमानात् क्रिय धातोः अपि आत्मनेपदम् एव न परस्मैपदम्। आम प्रत्ययवत् क्रियोनुप्रयोगस्य इति सूत्रात्। क्रिलिट इत्यनुप्रयोगे भवति दयाञ्चक्रे, भूलिट इत्यनुप्रयोगे दयां बभूव, अश्लिट इत्यनुप्रयोगे दयामास। लुटि दयिता, लिटि दयिष्यते, लोटि दयतां, लङि अदयत, विधिलिङि दयेत, आशीर्लिङि दयिशिष्ट, लुङि अदयिष्ट, लिङि अदयिष्यत एवं रूपाणि भवन्ति। अग्रे अस्ति धातुः रय गतौ। गत्यर्थकः अयं रय धातुः। लटि रयते, लिटि एत्वाभ्यास लोपेन रेये रेयाते रेयिरे इत्यादीनि। लुटि रयिता, लिटि रयिष्यते, लोटि रयतां, लङि अरयत, विधिलिङि रयेत, आशीर्लिङि रयिशिष्ट, लुङि अरयिष्ट, लिङि अरयिष्यत। अग्रे धातुः अस्ति ऊयि तन्तु संताने। अयम् ईदित् धातुः अस्ति। ईदित्वं श्वीदितो निष्ठायाम् इति यणनिषेधार्थम्। ऊय धातुः अस्ति। ऊय धातोः लटि ऊयते ऊयते ऊयन्ते, लिटि अयं धातुः इजादिः गुरुमान् वर्तते। उकारः गुरुः अस्ति दीर्घत्वात्, अतः इजादेश्च गुरुमतो नृच्छः इति सूत्रेण लिटि आमि प्रत्यये आमः इति लिटो लुकि क्रिलिट भूलिट अश्लिट इत्येतेषाम् अनुप्रयोगे ऊयाञ्चक्रे ऊयां बभूव ऊयामास इत्यादीनि रूपाणि भवन्ति। लुटि ऊयिता, लिटि ऊयिष्यते, लोटि ऊयतां, लङि आडागमे आटश्च इति आकारस्य ऊकारस्य च स्थाने औकारे वृद्ध्यादेशे औयत, विधिलिङि ऊयेत, आशीर्लिङि ऊयिशिष्ट, लुङि औयिष्ट, लिङि औयिष्यत। अग्रे पूयि विशरणे दुर्गन्धे च। अयमपि ईदित् अस्ति, पूय धातुः अस्ति। अस्य अर्थद्वयम् उक्तं। विशरणम् अवयवानां शिथिलीभावः, दुर्गन्धश्च दुर्गन्धकरणम्। द्वयोः अर्थयोः वर्तते। लटि पूयते, लिटि पुपूये, लुटि पूयिता, लिटि पूयिष्यते, लोटि पूयतां, लङि अपूयत, विधिलिङि पूयेत, आशीर्लिङि पूयिशिष्ट, लुङि अपूयिष्ट, लिङि अपूयिष्यत। पूयते पुपूये इति लिटि एकं रूपं, लटि च एकं रूपम् उक्तम्। अग्रे धातुरस्ति कुनूयि शब्दे उन्दे च। उन्दनं क्लेदनं, क्लेदने शब्दकरणे शब्दक्रियायां क्लेदनक्रियायां च वर्तते। अयमपि ईदित् अस्ति। कुनूय धातोः रूपाणि लटि क्नूयते, लिटि
क्नूये, लुटि क्नूयिता, लिटि क्नूयिष्यते, लोटि क्नूयताम, लङि अक्नूयत, विधिलिङि क्नूयेत, आशीर्लिङि क्नूयिशिष्ट, लुङि अक्नूयिष्ट, लृङि अक्नूयिष्यत। ततः परम क्षमायि विधूनने इति धातुरस्ति, अयमपि ईदित् अस्ति, विधूननं कंपनम्, ईदित्वात् निषोधो भवति विदितो निष्ठायाम् इत्यनेन। क्षमाय धातोः रूपाणि लटि क्षमायते, लिटि च क्षमाये, क्षमाय इत्यस्य द्वित्वे क्षमाय क्षमाय पूर्वस्य अभ्यास संज्ञायां हलादिशेषे तत्र क्षमाय इत्यत्र का इति अवशिष्यते। ह्रस्व इति ह्रस्वे, आकारस्य आकारे, क ककारस्य कुहोश्चु इति चुत्वे, च चकारस्य अभ्यासे चर्च इति चर्त्वे चकार एव, एवं च अभ्यासे च इति रूपं भवति। उत्तरखण्डे क्षमाय इति प्रथम पुरुषैक वचनस्य तस्य स्थाने एष आदेशो भवति, तत्र एकारः शिष्यते, सम्मेलने चक्षमाय ए वर्णयोगे चक्षमाये इति रूपं भवति। चक्षमाये, चक्षमायाते, चक्षमायिरे इत्येवं प्रकारेण। लुटि क्षमायिता, लिटि क्षमायिष्यते, लोटि क्षमायताम, लङि अक्षमायत, विधिलिङि क्षमायेत, आशीर्लिङि क्षमायिशिष्ट, लुङि अक्षमायिष्ट, लृङि अक्षमायिष्यत। अग्रे स्फायि ओप्यायि वृद्धौ, वृद्धौ वर्ते एतौ द्वौ धातु वर्तेते, द्वावपि ईदितौ स्तः, किंच प्याय धातुः ओदित अपि वर्तते। आदिः ओकारः इति वर्तते, अन्त्यः ईकारः इति वर्तते। ओदित्वम् ओदितश्च इति निष्ठानत्वार्थं वर्तते। स्फाय धातोः रूपाणि लटि स्फायते, लिटि पस्फाये, शर्पूर्वाः खयः इत्यनेन हलादिशेषं बाधित्वा फकारः शिष्यते, सकारः आदिः लुप्यते। शरपूर्वकाः ये खयः ते शिष्यन्ते, शर अस्ति सकारः, तत्पूर्वकः खय अस्ति फकारः, स शिष्यते। फा इति शेषे आकारस्य ह्रस्वे फ, फकारस्य अभ्यासे चर्च इति चर्त्वे पकारः, एवं रूपं भवति पस्फाये। लिटि स्फायिता, लुटि, लुटि स्फायिता, लिटि स्फायिष्यते, लोटि स्फायताम, लङि अस्फायत, विधिलिङि स्फायेत, आशीर्लिङि स्फायिशिष्ट, लुङि अस्फायिष्ट, लृङि अस्फायिष्यत। एवमेव प्याय धातुः लटि प्यायते, आंग इत्युपसर्ग योगे आप्यायते, आप्यायनं प्रसिद्धम्। लिटि, लिटि रूपार्थम् अत्र प्रक्रिया अस्ति, सूत्रमस्ति, किं लिड्यङोश्च इति सूत्रम्। लिड्यङोः सप्तमी द्विवचनान्तम् इदं पदं च इति अव्ययम्, लिट् च यङ च, लिड्यङौ तयोः लिड्यङोः। अत्र प्यायः पि इति सूत्रम् अनुवर्तते, अतः सूत्रस्य अस्य अर्थो भवति लिटि यङि च प्यायः पि भावः स्यात्। प्याय धातोः स्थाने पि इति धातुः आदेशो भवति। कुत्र भवति? लिटि लकारे भवति, यङि प्रत्यये परे च भवति। अत्र लिट् लकारः अस्ति, प्याय धातोः लिटि लकारे, तस्मिन् परे लिड्यङोश्च इति सूत्रेण प्याय इति धातोः स्थाने पि इति आदेशे पि लिट् इति भवति।
लिटः स्थाने आत्मनेपदे प्रथम पुरुषैकवचने तादेशे तस्य स्थाने एषादेशे पी ए इति रूपं भवति। पी ए इत्यत्र धातोर द्वित्वे, पी धातोर द्वित्वे कृते पी पी ए इति रूपं पूर्वस्य अभ्यास संज्ञायां तत्र हल्तु एक एव वर्तते, अतः हलादिशेषस्तु न प्राप्नोति एकस्यैव हल्त्वात्। तत्र ईकारस्य ह्रस्वः इति ह्रस्वे पीपी ए इति अचि प्रत्यये परे ईकारस्य अचिष्णु धातु भ्रुवाम योरियंगौ इति प्राप्तम् इयङादेशं बाधित्वा एरने काचो संयोग पूर्वस्य इत्यनेन यण भवति। अत्र गुणस्तु न भवति। लीलादेशस्य अपितः ए इत्यस्य कित्वात् असंयोगाल लिट् कित्, असंयोगात् परः यः अपित् लिट् स कित् भवति। अपित् लिट् अस्ति तादेशः एकारः, तस्य कित्वात् गुणो न भवति। गुणाभावे इको यणचि इति प्राप्तं यणं बाधित्वा अचिष्णु धातु भ्रुवाम इति इयं प्राप्नोति, तं बाधित्वा एरनेकाचो संयोग पूर्वस्य इति यण भवति। यणि कृते रूपं भवति पिप्ये, पिप्ये पिप्याते पिप्पिरे, पिप्पिषे पिप्याते पिप्पिड्वे पिप्पिद्वे विभाषेतः इति विकल्पेन धत्वं भवति। पिप्ये पिप्पीवहे पिप्पीमहे। पुनः प्रसंग विज्ञानात् पी शब्दस्य द्वित्वम् एरनेकाचः इति यण् पिप्पि। अत्र प्रक्रियायां प्याय धातोः लिटि लिटः स्थाने प्रथम पुरुषैकवचने तादेशे तस्य स्थाने एषादेशे प्याय ए इत्यस्याम् अवस्थायाम् ए इति लिटि परतः प्याय इति धातोः द्वित्वमपि प्राप्तम् लिटि धातोरनभ्यासस्य इत्यनेन। किंच लिड् यङोश्च इति सूत्रेण प्याय इत्यस्य स्थाने पी इति आदेशः अपि प्राप्तः। उभयोर्मध्ये किं कार्यं विधेयम् इति प्रश्ने विप्रतिषेधे परं कार्यम् इत्यनेन परत्वात् द्वित्वं बाधित्वा पी इति आदेशो विधीयते। तदनन्तरं पी ए इत्यत्र लिटि धातोरनभ्यासस्य इत्यनेन पी शब्दस्य द्वित्वमपि क्रियते। तत्र अयं प्रश्नो जागर्ति यत् यदा द्वित्वं परत्वात् बाधित्वा पी आदेशः कृतः तदा पी आदेशानन्तरं द्वित्वं कथं भवेत्। यतोहि विप्रतिषेधे यद् बाधितं तद् बाधितमेव, न तु बाधितं तत् कार्यं पुनः प्रवर्तितुम् अर्हति। इयं परिभाषा अस्ति। यद्वित्व पी इत्यादेशयोर्मध्ये विप्रतिषेधे परत्वात् द्वित्वं बाधित्वा पी इति आदेशे कृते पुनः विप्रतिषेधे यद् बाधितं तद् बाधितम् एव इति परिभाषा विरोधात् द्वित्वं भवितुं नार्हति इति प्रश्नः अस्ति। तस्य प्रश्नस्य समाधानम् आचार्येण क्रियते पुनः प्रसंग विज्ञानात् पी शब्दस्य द्वित्वम्। अस्ति परिभाषा सकृद्गतौ विप्रतिषेधे यद् बाधितं तद् बाधितमेव, किन्तु सहैव तदनन्तरम् इयमपि परिभाषा जागर्ति पुनः प्रसंग विज्ञानात् सिद्धम्।
क्वचित् इष्टस्थलानुरोधेन इष्टप्रयोगानुरोधेन विप्रतिषेधेन परत्वात् बाधितेपि कार्ये यद् बाधितं तदपि कार्यं प्रवर्तते चेत् प्रवृत्तिम् अर्हति चेत् प्रवर्तते एव। अत्र अनया परिभाषया पुनः प्रसंग विज्ञानात् सिद्धम् इत्यनया परिभाषया द्वित्वं बाधित्वा यद्यपि पी इति आदेशो जातः तथापि पी इति आदेशे जाते सति तदनन्तरं पुनः द्वित्वं प्राप्नोति तद्द्वित्वम् अनया परिभाषया प्रवर्तते जायते तदनन्तरम् एव इष्ट प्रयोग सिद्धिर्भवति। अतः पुनः प्रसंग विज्ञान परिभाषया पि इत्यादेशानन्तरं द्वित्वे कृते पिप्ये इति रूपं सिद्ध्यति। तत्र पिप्ये इत्यत्र पि इति उत्तरखण्डे ईकारस्य एरने काचो संयोग पूर्वस्य इत्यनेन यण् प्रवर्तते इति स्मारयति आचार्यः। अतः रूपाणि भवन्ति पिप्ये पिप्याते पिप्पिरे इत्यादीनि। स्पष्टम्। अग्रे प्याय धातोः लुटि रूपाणि प्यायिता प्यायितारौ प्यायितारः प्यायितासे प्यायिताशाते प्यायिताद्वे प्यायिताहे प्यायितास्महे प्यायितास्महे। लृटि प्यायिष्यते लोटि प्यायताम् लङि अप्यायत विधिलिङि प्यायेत आशीर्लिङि प्यायिशीष्ट। इदानीं लुङि रूपं वक्तव्यम्। तत्र प्रक्रिया विशेषं स्मारयति आचार्यः। लुङि प्रथम पुरुषैक वचने त प्रत्यये परतः चिलेः स्थाने प्राप्तं सिजादेशं बाधित्वा विकल्पेन चिण आदेशो भवति। चिणादेश विधायकं सूत्रं वर्तते दीप जन बुध पूरी ताई प्यायिभ्योऽन्यतरस्याम्। दीप जन बुध पूरी ताई प्यायिभ्यः इति पंचमी बहुवचनान्तं पदम् अन्यतरस्याम् इति अव्ययम्। दीपश्च जनश्च बुधश्च पूरिश्च तायिश्च प्यायिश्च इति दीप जन बुध पूरी ताई प्याययः तेभ्यः पूरी ताई प्यायिभ्यः। दीप जन बुध पूरी ताई प्याययः तेभ्यः दीप जन बुध पूरी ताई प्यायिभ्यः। एभ्यः धातुभ्यः दीप धातोः जन धातोः बुध धातोः पूर्व धातोः ताय धातोः प्याय धातोश्च परस्य चिलेः स्थाने चिण् भवति। चिलेः इति चिलेः सिच् इति सूत्रात् चिलेः इति पदम् अनुवृत्तं। चिण् ते पदः इति सूत्रात् चिण् इति पदम् अनुवृत्तं। ते इति च पदम् अनुवृत्तं। ते प्रथम पुरुषैक वचने आत्मने पदे त इति यः प्रत्ययः तस्य सप्तम्येक वचने रूपम् अस्ति ते। ते अर्थात् त इति प्रत्यये परे। आत्मने पदे प्रथम पुरुषैक वचने त इत्याख्ये प्रत्यये परे सति किं भवति चिलेः स्थाने चिण् भवति विकल्पेन। चिण्ते पदः इति सूत्रेण पद धातोः परस्य चिलेः स्थाने चिण् नित्यं विहितः। अनेन सूत्रेण दीपादिभ्यः धातुभ्यः परस्य चिलेः चिण् विकल्पेन विहितः पक्षे सिजपि भवति। दीप धातोः परस्य चिलेः चिण् भवति। दीपि दीप्तौ धातुरस्ति अतः लुङि रूपं भवति तस्य अदीपि चिण् पक्षे चिण् भावे अदीपिष्ट। एवं जन धातोः जनि प्रादुर्भावे अजनि अजनिष्ट तत्र चिणि परे उपधा वृद्धिर्न भवति जनिबध्योश्च इति वृद्धि निषेधो भवति।
अतः अजानी इति रूपं न भवति। अजनि अजनिष्ठ। बुध धातोः अबोधि अबुद्ध। अयं बुद्ध्य विकरणः बुध धातुः अनिट् वर्तते। पूर्व धातोः अपूरि अपूरिष्ट। ताय धातोः अग्रे आगच्छति ताय धातुः अतायि अतायिष्ट। अप्याय धातुः अयमेव उदाह्रियमाणः अस्ति तस्य अप्यायि अप्यायिष्ट रूपद्वयं भवति। प्रथम पुरुषैकवचने त शब्दे प्याय धातुः लुङि लुङः स्थाने प्रथम पुरुषैकवचने तादेशे अडागमे अप्यायत चलि लुङि इति चलौ चलेः स्थाने चलेः सिच् इति प्राप्तं सिजादेशं बाधित्वा दीपजन बुधपूरि तायि प्यायिभ्योऽन्यतरस्याम् इति सूत्रेण विकल्पेन चिणादेशे तत्र अनुबंध लोपे इकारः शिष्यते। अप्यायित त शब्दस्य चिनो लुक् इति अग्रे उच्यमानेन सूत्रेण लुक् भवति। चिनः परस्य त शब्दस्य लुक् भवति। त शब्दे परे एव चिन् भवति। अतः चिनः परः कः भवति? त प्रत्ययः। तस्य त प्रत्ययस्य लुक् संज्ञा प्रत्ययस्य अदर्शन से विद्यते। अतः चिनः परः यः प्रत्ययः त प्रत्ययः तस्य लुक् भवति। त शब्दस्य लुकि कृते किं रूपं जायते? अप्यायी। चिण भावे सिचि सिचः इडागमे अप्यायिष्ट। प्रथम पुरुषैकवचने रूपद्वयम्। अन्यत्र तु सिजादेश एव। अप्यायी अप्यायिष्ट अप्यायिषाताम् अप्यायिषत इत्यादीनि रूपाणि। लुङि अप्यायिष्यत तमेव। एवं च प्याय धातोः रूपाणि जातानि। चिनो लुक् इति सूत्रस्यापि अर्थः करणीयः। चिनः परस्य त शब्दस्य लुक् स्यात्। चिनः इति पंचम्येकवचनान्तम्। अतः अर्थो भवति चिनः परस्य लुक् भवति। चिनः परः कः यस्य लुक् भवति? चिनः परः त प्रत्ययः। कुतः? त प्रत्यये परतः एव चिणादेशो भवति। अतः चिनः परः यः त प्रत्ययः तस्य त प्रत्ययस्य लुक् भवति इति सूत्रार्थः। रूपम् अप्यायी अप्यायिष्ट इति उक्तमेव। अतः अत्रैव भवतु पाठविरामः। ओम शांति शांति शांति।